ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यं ग्रन्थं पठन्तः स्मः। तस्य च ग्रन्थस्य परिभाषाप्रकरणे वयं स्मः। तत्र षष्ठीस्थाने योगा इति सूत्रमादाय कश्चन विचारः प्रवर्तते। यद्यपि सूत्रस्य अर्थं वयम् अवगतवन्तः स्मः, सूत्रस्य उदाहरणमपि दृष्टम् अस्ति अस्माभिः, तत्रापि तत्र उद्ग्रन्थस्थाः शास्त्रीयाः विषयाः केचन सन्ति चर्च्यमानाः। गतपाठे तावत् अस्माभिः तत्र अस्मिन् शास्त्रे सर्वत्र या षष्ठी श्रूयते सा षष्ठी स्थाने योगा षष्ठी एव न भवति, अपितु तत्र क्वचित् यत्र षष्ठ्याः अर्थः अवयवावयविभावात् सम्बन्धः, यत्र षष्ठ्याः अर्थः शास्त्रेऽपि प्रयुक्तायाः षष्ठ्याः अर्थः तादृशः अस्माभिः अवगम्यमानः वर्तते। कीदृशः? अवयवावयविभावसम्बन्धः अथवा अवयवावयविभावादिसम्बन्धः यः अस्माभिः अवगम्यमानः वर्तते, तत्र तु एषा नाम तत्र षष्ठीस्थानयोग इत्यस्याः परिभाषायाः उपस्थितिः नैव भवति इति। एषा परिभाषा तु तत्रैव उपतिष्ठते यत्र अनियमः कश्चन जायमानः वर्तते। अनियमः च क्व? यत्र षष्ठ्याः श्रवणेन तस्याः अनिर्धारितसम्बन्धविशेषत्वं तत्र बुद्ध्यमानं भवति, अथवा तस्याः षष्ठ्याः कः अर्थः इत्येव न ज्ञायमानं भवति। अतः तत्र अस्माभिः दृष्टम् ऊदुबधायाः गोहः इत्यत्र तु गोहः इति षष्ठ्याः श्रवणेन उपधा इति पदान्तरसमव्याहारद्वारा अवयावयवैर्भावसम्बन्धः गम्यमानः भवति इति कृत्वा तत्र या षष्ठी सा षष्ठी सम्बन्धषष्ठी भवति इति। परन्तु उपधायाः इत्यत्र तु अनिर्धारितसम्बन्धविशेषा एव षष्ठी वर्तते इति कृत्वा तस्याः षष्ठ्यास्तु तत्र स्थाने योगात्वम् अस्माभिः अवगन्तव्यम् एव। एते विषयाः पठिताः। तदनन्तरं द्विविधः विग्रहः, स्थाने योगाः यस्याः इति विग्रहः अपि दृष्टः, स्थानेन योगाः यस्याः स्थाने योगा इति पूर्वं दृष्टः विग्रहः अपि अस्माभिः पुनः तत्र चर्चितः। पुनस्तत्र भाष्यस्थाः अपि विचाराः अस्माभिः केचन दृष्टाः। उद्ग्रन्थस्थाः विचाराः ये अत्र किञ्चित् स्पृष्टाः व्याख्यात्रा, तेऽपि अत्र विषयाः स्पृष्टाः। तेषाञ्च साक्षात् उद्ग्रन्थेषु प्रौढग्रन्थेषु विचारितानां विचाराणां तथा अस्माभिः अत्र अन्तः प्रविश्य मन्थनं न कृतं। तत् कुतः इति चेत् अन्यथा सम्पूर्णतया उद्ग्रन्थस्थः एव विषयः अत्र आरब्धः भवति। अतः उद्ग्रन्थस्थविचारार्थं तु उद्ग्रन्थः एव उद्घाट्य द्रष्टव्यः, तत्र विद्यमानेन क्रमेण अस्माभिः अध्येतव्यं। कदाचित् तत्र विचाराणां पठनात् पूर्वम् अन्येपि विचाराः अस्माभिः ज्ञातव्याः इति तत्र स्पष्टता विधेया। ततश्च अन्तिमा पङ्क्तिः अस्माभिः पठिता आसीत् व्याख्यायाः। तद्व्याख्याने च शब्दरत्ने शब्देन्दुशेखरे च बहुधा प्रपञ्चितम् इति। एवञ्च सप्तमः पाठः गतपाठः प्रवृत्तः। इदानीम् अष्टमः पाठः प्रवर्तते परिभाषाप्रकरणस्य। अस्मिन् पाठे तत्र वयम् अग्रे तत्र प्रत्युदाहरणविचारं यम् आरब्धवान् अस्ति व्याख्याता तं पश्यामः। पृच्छति, किं पृच्छति? अनिर्धारितेति किम् इति।
नाम अनिर्धारितसम्बन्धविशेषा षष्ठी इति कुतः? यद्यपि अयं विचारः अस्माभिः पठितः एव अस्ति, ऊदुपधाया गोः इत्यत्र अयं विचारः स्पष्टः जातः एव। अतः तथापि अत्र पुनः सः तं विचारं स्पष्टीकुर्वन् कथयति ऊदुपधायाः इत्यत्र गोः इति षष्ठ्याः समानार्थकत्वं मा भूत् इति। क्षन्तव्यः, स्थानार्थकत्वं मा भूत् इति। क्व ऊदुपधायाः गोः इत्यत्र यदि अत्रापि गोः इत्यस्य स्थानार्थकत्वं स्यात् तर्हि किं स्यात्, का आपत्तिः स्यात्, तद् अग्रे कथयन् अस्ति। किं कथयति? सा आपत्तिः किञ्चित् ईषदिव इङ्गितेन मया गतपाठेऽपि उक्ता आसीत्, अधुना तु स्पष्टतया अत्र व्याख्याता कथयन् अस्ति। किं कथयति पश्यन्तु। सति तु तत्रापि स्थानार्थकत्वे, तत्र नाम ऊदुपधायाः गोः इत्यत्र, तत्रापि गोः इति यत् षष्ठ्यन्तं प्रयुक्तं तस्य कृते इदमुच्यमानं वर्तते। तत्र सति तु तत्रापि स्थानार्थकत्वे गोः अन्त्यस्य, नाम गुह इति यः धातुः तत्र गोः इत्यनेन गृह्यते, तस्य अन्त्यस्य, नाम तत्रापि अलोन्त्यस्य इति काचित् परिभाषा अग्रे पठिष्यते। तस्याः परिभाषायाः उपस्थित्या, नाम या परिभाषा षष्ठीस्थाने योग इत्यस्य नियामिका परिभाषा भवति, अग्रे अस्माभिः पठिष्यते। तस्याः परिभाषायाः उपस्थित्या तत्र गोः अन्त्यस्य, नाम निगूहति इत्यत्र गुह धातोः अन्त्यः यः हकारः, तस्य हकारस्य गोः अन्त्यस्य उपधामात्रस्य च ऊत् स्यात् इति। नाम गुह इत्यस्य अन्त्यस्यापि स्यात् उपधामात्रस्य, उभयोः ऊकारान्तता स्यात्। तथा चेत् गू हू गोः अन्त्यस्य इत्युक्तं खलु, अन्त्यस्यापि स्यात् उपधामात्रस्यापि स्यात्। यदि स्थाने योग इति षष्ठी तत्र उपस्थिता, यतः षष्ठीस्थाने योग इत्यस्य अलोन्त्यस्य इति इतोपि एका नियामिका परिभाषा उक्ता वर्तते। षष्ठीनिर्दिष्टस्य अन्त्यस्य एव अलः आदेशः स्यात् इति विषयः अलोन्त्यस्य इति सूत्रपठनसमये स्पष्टः भविष्यति। अपेक्षितं चेत् तत्र अलोन्त्यस्य इति सूत्रपठनसमये एषा पङ्क्तिः पुनः पठ्यते यदि पुनः अवगमनं स्यात्। कानिचन प्रकरणानि अथवा केचन विषयाः तथा भवन्ति, तत्र सकृच्छ्रवणेन अथवा एकवारं तत्र पठनेन वा ते विषयाः स्पष्टाः न भवन्ति। ते विषयाः कदाचित् तेषां विषयाणाम् अवगमनाय अन्ये ये विषयाः अस्माकम् अपेक्षिताः भवन्ति, तेषां विषयाणाम् अवगमनात् परमेव ते विषयाः अवगताः भवन्ति, पौर्वापर्यसम्बन्धस्थापनपूर्वकम्। अतः एषा पङ्क्तिः यदि भवताम् अलोन्त्यस्य इति सूत्रपरिचयः ईषद्वा वर्तते तर्हि अवगम्येत। अन्यथा अलोन्त्यस्य इत्यत्र गत्वा अधुनैव भवन्तः पादटिप्पणीं स्थापयितुं शक्नुवन्ति, अथवा टिप्पणीपुस्तिकायाम् इदं लेखितुं शक्नुवन्ति यत् अलोन्त्यस्य इति सूत्रं पठित्वा तत्र अनिर्धारिते इति किम् इत्यत्र प्रत्युदाहरणे कृतः विचारः अस्माभिः पुनः द्रष्टव्यः, तदा दृढता भवति विचारेषु। समीचीनं। तर्हि किं कथयति? गोहोन्त्यस्य, नाम गुह इत्यस्य अन्त्यस्यापि उपधामात्रस्यापि ऊत् स्यात् इति। अतः तत्र उपधामात्रवर्णः नाम हकारस्यापि ऊत् स्यात्, उपधावर्णस्यापि स्यात्। तर्हि गू इत्येव अवशिष्येत। तर्हि निगू अति, ततः गुणः अवादेशः निगव्ति इति किमपि अनिष्टः प्रयोगः स्यात्, यस्तु नापेक्षितः। समीचीनम्। अतः तत्र अनिर्धारिता इत्युक्तम् इत्यत्र व्याख्यानात् सूत्रार्थः कृतः। अनिर्धारितसम्बन्धविशेषा षष्ठी इति। यदि एवं रीत्या सूत्रार्थः न क्रियेत तर्हि तु तत्र तन्नाम सर्वत्रापि, नाम अस्मिन् शास्त्रे समग्रापि या षष्ठी श्रूयमाणा वर्तते तत्र सर्वत्रापि षष्ठीस्थाने योग इत्यस्याः परिभाषायाः उपस्थितिः स्यात्। तेन तदेव निगूहति इत्यादीनां प्रयोगाणां सिद्धिर्न स्यात्,
विशिष्टाः प्रयोगाः अस्माकं सविधे उपलब्धाः स्युः। तत्र तादृशी एषा अव्यवस्था न भवेत् इति कृत्वा एव तत्र अनिर्धारितसम्बन्धविशेषा षष्ठी इति समग्रमपि व्याख्यानं भाष्यादिग्रन्थानां तत्र स्वारस्यं च दृष्ट्वा तत्र ऋषेः पाणिनेः अभिप्रायः इत्थम् अत्र प्रकट्यते। समीचीनम्। अस्तु, ततः अग्रे किं कथयति तत् पश्यामः। इदानीम् अत्र विशिष्टः कश्चन विचारः कर्तव्यः अस्ति। तत्र स्थानञ्च प्रसङ्गः इति मूले उक्तम् अस्ति खलु। नाम स्थानं नाम किं, स्थानम् इत्यनेन किम् अवगम्यते तद्विषये अग्रे इदानीं चर्चा कर्तव्या वर्तते। परन्तु तस्य अवतरणिका आदौ सम्यक्तया अवगन्तव्या। अवतरणिका यदि सुष्ठुतया अवगता तर्हि विषयस्य स्पष्टता अपि जायते। समीचीनं। किं कथयति? ननु इत्यतः अतीव अपेक्षितः विचारः अस्ति। यतः अग्रे याः परिभाषाः अस्माभिः पठ्यन्ते ताभिः परिभाषाभिः अस्य विचारेण सह सम्बन्धः वर्तते। अग्रे अस्माभिः स्थानेन्तरतमः इति परिभाषा पठिष्यते। ततः परं यत्रानेकविधमान्तर्यं तत्र स्थानतान्तर्यं बलीयः इत्यपि पठिष्यते। अतः तत्र परम्परया कश्चन सम्बन्धः वर्तते। अतः अयं विचारः तत्र सूक्ष्मतया अवगन्तव्यः। इतः पूर्वं भवद्भिः षष्ठीस्थाने योगः इत्यस्य व्याख्यायां समग्रम् अवगतं वा न वा चिन्ता नास्ति। तत्र यदि अनिर्धारितसम्बन्धविशेषा षष्ठीस्थाने अनिर्धारितसम्बन्धविशेषा षष्ठीस्थाने योगा बोध्या इति तस्य सूत्रस्य कथं प्रवृत्तिः क्व च एषा परिभाषा उपतिष्ठते इति एतावान् विषयः यदि अवगतः पर्याप्तः सद्यः। परन्तु एषः विषयः तु जागरूकतया श्रोतव्यः, अवगन्तव्यः। स्थानं नाम प्रसङ्गः, कथं प्रसङ्गः इति चेत् उच्यते। किं कथ्यते? ननु स्थानशब्दः आधारवाची लोके प्रसिद्धः। एवं वा न वा? स्थानं यथा राजा सिंहासने उपविशति तर्हि राज्ञः उपवेशनस्य स्थानं किं? सिंहासनम्। अतः तत् तेन बोधः कः जायते? कस्यचित् आधारस्य बोधः जायते। अतः स्थानं नाम कश्चन आधारः इत्यर्थः। एवं खलु। तदेव उच्यते स्थानशब्दः आधारवाची लोके प्रसिद्धः। लोके तस्य आधारवाचकत्वेन प्रसिद्धिर्वर्तते न वा? यथा उदाहरणानि ददाति तत्र। यथा शिवस्थानं कैलासः। एवमेव सर्वत्रापि सरलतया बोधयेते इति व्याख्याता तर्हि तु आनन्दः एव स्यात्। न एकः विषयः उच्यते। याः क्लिष्टाः पङ्क्तयः उद्ग्रन्थस्यापि दीयन्ते किल, ताः अपि एवमेव सम्यक्तया सरलीकृत्य यदि वदति तर्हि तु कस्यचित् बोधयितुः अपेक्षा एव न स्यात्। अस्तु, अग्रे कथयति। यथा शिवस्थानं कैलासः। नाम लोके आधारवाचकः एषः स्थानशब्दः खलु उपयुज्यते। तत्र उदाहरणानि यच्छन्नस्ति। शिवस्थानं कैलासः नाम कैलासः शिवस्य वासस्य आधारभूतः वर्तते। अतः तत्र अस्मिन् वाक्ये स्थानशब्देन वयं तत्र आधारम् अवगच्छामः। नाम शिववासाय यद् आधारभूतः वर्तते सः कैलासः। अग्रे विष्णुस्थानं वैकुण्ठः इत्यादौ। वैकुण्ठः विष्णोः स्थानं वर्तते इत्यादिषु वयं पश्यामः स्थानशब्दः आधारवाचकः दृश्यते। नाम प्रसङ्गानुरोधेन अर्थानुरोधेन च। तर्हि कथयति अग्रे।
एवञ्च इकः यणचि इकः यण अचि नाम इको यणचि इत्यादौ षष्ठ्याः स्थानार्थकत्वे एवं खलु षष्ठी स्थाने योगाबोध्या इति खलु अस्माभिः उक्तं षष्ठ्याः स्थाने इति अर्थः कर्तव्यः इति उक्तमेव खलु अतः कथयति षष्ठ्याः स्थानार्थकत्वे प्रकृत्यर्थस्य नाम प्रकृतिः या वर्तते तस्य अर्थस्य नाम इकः इत्यत्र षष्ठी का ङस् प्रकृतिः का इक् इति अतः कथयति नाम षष्ठ्याः स्थानार्थकत्वे नाम यदि षष्ठ्याः तत्र स्थानार्थकत्वम् अस्माभिः स्वीक्रियमाणः वर्तते एव षष्ठीस्थाने योगा इति परिभाषाबलात् प्रकृत्यर्थस्य नाम इक् इति या प्रकृतिः वर्तते तस्य यः अर्थः तस्य अर्थः कः इ ऊर् लृ प्रकृत्यर्थस्य तत्र निरूपकत्वेन अभेदेन वा अन्वये नाम प्रकृत्यर्थस्य निरूपकत्वं भवति अतः निरूपकत्वेन सति अभेदेन वा अन्वयेन अभेदेन अन्वयः स्यात् केन सह स्थान इत्यनेन सह नाम स्थानं किम् अस्ति इक् इक् किम् अस्ति स्थानम् अन्वये सति इकोधिकरणे यण् स्यात् इति नाम इको यणचि इत्यस्य अर्थः कः स्यात् इकः अधिकरणे यण् स्यात् इति अधिकरणं नाम स्थानं तच्च तादृशं यत् लोके व्यवह्रियमाणं वर्तते तत्र बुद्धिं कुर्वन्तु अधुना तर्हि अर्थः कः स्यात् इकः अधिकरणे यण् स्यात् इति अर्थः स्यात् अग्रे कथयति इगधिकरणको यण् स्यात् इति वा अर्थः स्यात् नाम यः यण् अस्ति सः इगधिकरणकः वर्तते नाम इक् यस्य अधिकरणं वर्तते अधिकरणं नाम स्थानं वर्तते अथवा आधारः वर्तते इत्यर्थः अधिकरणं नाम आधारः एवं खलु नाम इक् इत्यस्य यत् स्थानं वर्तते तस्मिन् स्थाने यण् स्यात् इति अग्रे कथयति ततः इकः निवृत्तिः न स्यात् नाम इकः अधिकरणं नाम इकः यत् स्थानं वर्तते नाम इकः स्थानं क्व उदाहरणेषु दधि अत्र सुधि उपास्यः इत्यादिषु इकः यद् अधिकरणं वर्तते तस्मिन् अधिकरणे एव यण् स्यात् तर्हि इकः निवृत्तिः न स्यात् परन्तु इका सह एव क्वचिदागत्य तस्मिन्नेव अधिकरणे यण् अपि तिष्ठेत् तर्हि दधि अत्र इत्यादौ दधि इत्यस्य निवृत्तिः न इकारस्य निवृत्तिः न स्यात् दधि इत्यत्र यः ईवर्णः तस्य ईवर्णस्य निवृत्तिः न स्यात् परन्तु तस्मात् अग्रे वा पृष्ठे वा क्वचिद् वा आगत्य तस्मिन् एव अधिकरणे नाम तस्मिन् एव स्थाने नाम तस्मिन् एव आधारे कुतः यदि वयं स्थान इत्यस्य आधारार्थं यथा लोके प्रसिद्धः वर्तते तमेव अर्थं यदि वयं स्वीकुर्मः तर्हि अतः तत्रैव आगत्य क्वचित् य स्यात् यण् स्यात् तर्हि दधि य अत्र एवम् एतादृशी काचित् स्थितिः तत्र लभ्येत परन्तु इकः तु निवृत्तिः न स्यात् अतः एतादृशः अर्थः अत्र इदानीं लभ्यमानः वर्तते कथम् इकः स्थाने यण् स्यात् इति स्थाने योगाषष्ठी यदि उच्यमाना वर्तते सूत्रेण तर्हि तत्र स्थाने योगा एषा षष्ठी अस्ति सत्यं परन्तु स्थानं नाम किम् इत्यपि खलु अस्माभिः तर्हि तत्र स्पष्टता कर्तव्या इत्युच्यते तर्हि तदर्थं कथयति अग्रे स्थानञ्च प्रसङ्गः मूले उक्तं खलु स्थानञ्च प्रसङ्गः स्थानं नाम किम् अत्र स्थानमत्र प्रसङ्गः वर्तते इति तत्र प्रसङ्गः कथम् इति चेत् तत्र एकं निदर्शनं ददाति उदाहरणं ददाति लौकिकम् उदाहरणं नाम स्थानं कथं प्रसङ्गः अत्र भवति नाम स्थानस्य प्रसङ्गार्थं स्वीकृत्य कथम् अत्र इकः निवृत्तिः भवति यणः च प्रसक्तिः भवति दधि अत्र इत्यादिषु इकः कथं तत्र निवृत्तः भवति नाम तत्र न तिष्ठति अपि तु तस्य स्थाने
यण् इत्यस्य य इत्येव भवति इति। तत् कथं भवति इति उच्यमानं वर्तते। तदर्थम् अग्रे कथयति, क्वचिद् आभिचारेष्टौ अथवा अभिचारेष्टौ इति। इष्टिः नाम तत्र यज्ञः, अभिचारो नाम तत्र कोशे उच्यते, शब्दकल्पद्रुमकारस्तु हिंसाकर्म इत्येव कथयति। नाम आभिमुख्येन शत्रुवधार्थं चारः नाम कार्यकरणं यद्भवति तद् अभिचारः इत्युच्यते। नाम हिंसाकर्म इति, अमरकोशकारः अपि हिंसाकर्म इति उच्यते। नाम तादृशाः यागाः अस्माभिः क्रियन्ते, एतया कामनया क्रियन्ते। नाम ये अस्माकं दुष्टाः शत्रवः वर्तन्ते, ये अस्माकं राष्ट्रस्य हानिं कुर्वन्ति, तेषां नाशः भवतु, तदर्थम् ईश्वरस्य सविधे प्रार्थ्यते। अतः तादृशकर्म अभिचारकर्म इत्युच्यते। अर्थात् तदेव मारणादिफलकतान्त्रिकप्रयोगविशेषः स च षड्विधः: मारणं, मोहनं, स्तम्भनं, विद्वेषणम्, उच्चाटनं, वशीकरणम् इति तन्त्रसारः इत्यादिषु ग्रन्थेषु तत्र उक्तं वर्तते। नाम इमाः विद्याः काश्चन याभिः विद्याभिः शत्रूणां तत्र नाशः भवतु इति। तर्हि तन्निमित्तीकृत्य क्रियमाणः यः यागविशेषः, तस्मिन् यागविशेषे एतादृशः प्रसङ्गः दृश्यते, एतादृशानि वचनानि दृश्यन्ते। कीदृशानि वचनानि उच्यते? दर्भाणां स्थाने शरैः प्रस्तरितव्यम् इति। शब्देन्दुशेखरे अयं विचारः उक्तः अस्ति, अतः सः विचारः अत्र उच्यमानः वर्तते। अतः किमुक्तं नाम, इदानीं वयं किम् अत्र अवगच्छन्तः स्मः? नाम स्थानं नाम प्रसङ्गः, स्थानं प्रसङ्गः भवति इति अर्थम् अवगत्य अस्माभिः पश्चात् कः अर्थः अत्र स्वीकर्तव्यः वर्तते? नाम इकः स्थाने यण् भवति इत्यस्य कः अर्थः अस्माभिः ग्राह्यः भविष्यति? नाम इकः निवृत्तिः भवति, इकारस्य निवृत्तिः भवति, तस्य स्थाने यः आगच्छति, न तु तस्मिन्नेव अधिकरणे यदधिकरणम् इ इत्यस्य वर्तते तत्रैव आगत्य य इत्यपि आगत्य तिष्ठति इति। एतादृशः अर्थः तु नापेक्षितः। सा च स्पष्टता स्थानं नाम प्रसङ्गः भवति, प्रसङ्गस्य अर्थम् अभिज्ञाय सा स्पष्टता अस्माकं भविष्यति। तर्हि तदर्थं कथयन्नस्ति। नाम क्वचित् आभिचारेष्टौ नाम अभिचारादि इष्टौ नाम नाम मारणादि यज्ञे तत्र उच्यते किं? दर्भाणां स्थाने शरैः प्रस्तरितव्यम् इति। नाम तत्र यज्ञे दर्भाः स्थाप्यन्ते, तेषां दर्भाणां स्थापनस्य विभिन्नानि प्रयोजनानि भवन्ति। तत्र दर्भैः तत्र समूहनं कर्तुं वा, नाम तत्र यज्ञवेदिकायां कीटादीनां प्रवेशानां भवतु, अथवा तत्र तुषकेशादयः ये वर्तन्ते तेषां दर्भैः तत्र समूह्य तेषां निवारणं भवतु। एतादृशानि विभिन्नानि प्रयोजनानि दृष्टानि अदृष्टानि च दर्भाणां तत्र प्रस्तारणे भवति यागादिषु। तत्र अभिचारेष्टौ क्वचित् दर्भाणां स्थाने शरैः प्रस्तरितव्यम् इत्युच्यते। दर्भाः ये वर्तन्ते तेषां स्थाने शराः नाम बाणविशेषाः, तैः प्रस्तरितव्यं। नाम शराणां तत्र प्रस्तरणं कर्तव्यं। कुतः? यतः अभिचारेष्टिः एषा वर्तते, अस्माभिः कस्यचित् मारणं कर्तव्यमस्ति, अस्माकं शत्रुः वर्तते, अतः तत्र शराणां तत्र प्रस्तरणं कर्तव्यम् इत्यर्थः। तर्हि तत्र किं क्रियते? तत्र किं भवति इति चेत्, तादृशप्रसङ्गे किं भवति इति चेत् तत्र कथयति, दर्भाणां शरैः प्रस्तरितव्यं नाम दर्भाणां स्थाने शरैः प्रस्तरितव्यम् इत्यत्र स्थानशब्दस्य प्रसङ्गे दर्शनादिति भावः। नाम तद् इष्टौ नाम तस्मिन् यागे तत्र दर्भाणां तत्र स्थाने नाम दर्भाणां निवृत्तिः क्रियते, दर्भाः ततः अपाक्रियन्ते, तेषां स्थाने च शराः स्थाप्यन्ते इति यदुच्यते, तत्र स्थानशब्दस्य प्रसङ्गार्थः तत्र अवगम्यते। नाम दर्भाणां
प्रसङ्गे सति नाम यत्र यत्र तस्मिन् यागे दर्भाणां प्रसङ्गः आगच्छति तत्र तत्र दर्भाः अपाकरणीयाः, तेषां दर्भाणां स्थाने शराः प्रस्तरितव्याः, शराः प्रस्तरणीयाः इति तत्र तादृशः प्रसङ्गः दृश्यते। अतः तत्र स्थानशब्दस्य प्रसङ्गः इत्यर्थः अवगम्यते। नाम यत्र यत्र दर्भाणां प्रसङ्गः तत्र तत्र तस्मिन् प्रसङ्गे दर्भाणाम् अपाकरणं कृत्वा शराः तत्र स्थापनीयाः इति यथा तत्र तद्वद् अत्रापि तदेव अग्रे कथयन् अस्ति। नाम एवञ्च तत्र यथा शरैः दर्भाः निवर्तन्ते तदेव स्पष्टीकुर्वन् कथयन् अस्ति। नाम शरैः यथा दर्भाः निवर्तन्ते, नाम तत्र दर्भाः न स्थाप्यन्ते परन्तु शराः एव स्थाप्यन्ते, तद्वद् इको यणचि इत्यादावपि यणादिभिः इगादयः निवर्तन्ते इति। नाम इको यणचि इत्यैः तत्र इत्यादिभिः सूत्रैः तत्र इगादीनां नाम इक् इत्यादीनां दध्यत्र सुध्युपास्यः इत्यादिषु इगादयः ये वर्तन्ते तेषां निवृत्तिः भवति। अपि च ते यणादयः तत्र आगत्य तिष्ठन्ति इत्यर्थः। तर्हि इकः स्थाने यण् स्यात् इत्यस्य कः अर्थः? नाम इकः प्रसङ्गे प्राप्ते सति तत्र यण् भवति इत्यर्थः। यथा दधि अत्र इत्यत्र इको यणचि इत्यनेन इकां प्रसङ्गः प्राप्तः वर्तते अथवा इग्वर्णानां प्रसङ्गः प्राप्तः वर्तते। अतः तत्र षष्ठीस्थाने योगा इति सूत्रम् आगत्य यद् वदति नाम इकः स्थाने, तर्हि तस्य अर्थः कः वस्तुतः अवगन्तव्यः? इकः प्रसङ्गे इति अर्थः तत्र अवगन्तव्यः। तत्र इकः आधारे इति अर्थः न स्वीकर्तव्यः। यः लोके स्थानशब्दस्य आधारार्थः स्वीक्रियते सः अर्थः अत्र न स्वीकर्तव्यः, अपि तु अत्र इकः प्रसङ्गे इति अर्थम् आदाय इकः निवर्तकत्वं यणवर्णानां तत्र अवगन्तव्यम्। अतः तच्च अत्र क्वचित् यागविशेषे तत्र तुलनां कृत्वा तत्र यागविशेषस्य निदर्शनम् आदाय यथा शरैः दर्भाः निवर्तन्ते तद्वद् अत्रापि यण इक् निवर्तते, नाम तस्य निवृत्तिः भवति, सः तत्र न तिष्ठति। दधि अत्र इत्यत्र इकारः न तिष्ठति, अपि तु तस्य निवर्तनं भवति, तत् अपाकृत्य तत्र य तिष्ठति इति एवं रीत्या तत्र अवगन्तव्यम् इति अत्र स्वारस्यम् अर्थः। समीचीनम्। अग्रे किं कथयति? तत्र च यः प्रसक्तः निवर्तते, प्रसक्तः नाम विद्यमानः, एवं खलु? इको यणचि इत्यादिषु यः विद्यमानः वर्तते, प्रसक्तः अर्थात् विद्यमानः यः वर्तते, सः विद्यमानः यः निवर्तते नाम यस्य निवृत्तिं भवति, यस्य निवृत्तिः भवति, सः स्थानी इति व्यवह्रियते। स्थानम् अस्य अस्ति इति स्थानी, अर्थात् प्रसङ्गः अस्य अस्ति इति स्थानी अथवा प्रसङ्गी, सः स्थानी इति व्यवह्रियते। यः निवर्तयति सः आदेशः, नाम यः निवर्तयति, निवर्तनं कः करोति? यण् करोति। अतः यण् कः अस्ति? आदेशः वर्तते। स्थानी कः वर्तते? यस्य निवृत्तिः भवति। निवृत्तिः कस्य भवति? इकः भवति। अतः इकः अत्र स्थानी वर्तते, स्थानम् अस्य अस्ति इति स्थानी, तस्य निवर्तनं यः करोति सः भवति आदेशः इति विषयः अत्र बुद्धौ स्थापनीयः। स्थानी कः भवति? आदेशः कः भवति? यतोहि स्थानिवदादेशो नल्विधौ इत्यादि अतिदेशसूत्राणां पठनसमये तत्र अस्य विचारस्य महती काचित् अपेक्षा अस्माकं भविष्यति। अतः तत्र अस्माकं स्पष्टता स्यात्, कस्य निवृत्तिः जायमाना वर्तते, कस्य च तत्र कः च निवर्तकः तत्र वर्तते। अतः यस्य निवृत्तिः जायमाना वर्तते सः स्थानी, यः च निवर्तकः वर्तते सः आदेशः इत्यादि स्पष्टता अस्माकं तत्र भवेत् एव। समीचीनम्। ततः
एतावान् विशेषः अस्मिन् सूत्रे वर्तते। एवञ्च तत्र बहुविधव्याख्यानश्रवणेन अस्माभिः षष्ठीस्थानयोगः इत्यस्य सूत्रस्य अर्थः ज्ञातः। अत्र मूले सूत्रार्थः यावान् उक्तः तस्य अवगमनाय व्याख्यातः यावान् भागः अत्यावश्यकः तावान् भागः तु अस्माभिः निश्चयेन बुद्धौ स्थापनीयः एव। उदाहरणेषु कथम् अस्य स्पष्टता भवति, स्थानं नाम किं भवति इति एते अंशाः बुद्धौ नूनमेव तत्र अस्माभिः स्थापनीयाः भवन्ति। अग्रे तत् अस्माकं सौकर्येण विषयावबोधस्य कृते तत्र साहाय्यप्रदं भविष्यति। अस्तु, एतावता तर्हि षष्ठीस्थाने योगः इत्यपि परिभाषा अत्र अस्माभिः पठिता भवति। इदानीम् एतत् परिभाषा सम्बद्धपरिभाषा काचित् अग्रे पठ्यते। षष्ठीस्थाने योगः इत्युक्तं साक्षात् अग्रिमे एव सूत्रे षष्ठीस्थाने योगः इत्यत्र स्थानपदार्थः यः अस्माभिः चर्चितः तत् स्थानपदार्थसम्बद्धः कश्चन नियमः अथवा काचित् विशिष्टा व्यवस्था अस्माभिः अग्रे इदानीं पठ्यमाना वर्तते। सूत्रं वर्तते स्थानेन्तरतमः इति। तत्र स्थाने इति सप्तमी विभक्तेः एकवचनं भवति। अन्तरतमः इति प्रथमा विभक्तेः एकवचनं भवति। तत्र अन्तरतमः इत्यत्र तद्धितव्यवस्था काचित् अस्ति। नाम तद्धितार्थमादाय यत्र विग्रहः कश्चन ज्ञातव्यः। अतिशयेन अन्तरः अन्तरतमः इति। अतिशयेन अन्तरः अन्तरतमः व्याख्याता कथयिष्यति, अतः व्याख्यां प्रविशामः साक्षात्। स्थानं प्रसङ्गः इत्युक्तं वयं स्थानशब्दस्य प्रसङ्गः इति अर्थं विस्तरेण पठित्वा आगताः। उदाहरणपूर्वकं, निदर्शनपूर्वकं, दृष्टान्तपूर्वकं वा कोऽयं प्रसङ्गः अथवा स्थानम् इत्यस्य प्रसङ्गः इति अर्थः यः स्वीकृतः तत्र का विवक्षा, नाम प्रसङ्गशब्दस्यापि कः अर्थः इति अस्माभिः तत्र प्रवर्तकनिवर्तकभावमादाय कश्चन विशिष्टः अर्थः स्थानशब्दस्य ज्ञातः। अतः कथयति स्थानं प्रसङ्गः इत्युक्तं, नाम इति पूर्वं स्पष्टीकृतम् अस्माभिः। नाम प्रसङ्गः नाम स्थानं प्रसङ्गः भवति। नाम तत्र कश्चन निवर्तकः भवति, कश्चन निवर्त्यः भवति, कश्चन निवर्तकः भवति। दर्भाणां शरैः प्रस्तरितव्यम् इत्यादौ यथा तथा, अथवा इकः यणचि इत्यादौ यथा तथा। कथयति अग्रे स्थाने इत्यस्य तु बोधः कारितः, स्मारितः, नाम स्थानशब्दस्य अर्थः कः इति स्मारितम्। अग्रे कथयति अन्तरशब्दोऽत्र सदृशपर्यायः। नाम सूत्रे अन्तरशब्द अन्तरतमः इति खलु प्रयुक्तं, तत्र अन्तरशब्दः सदृशपर्यायः भवति इत्यर्थः। कथयति अतिशयितः अन्तरः अन्तरतमः। तत्र अतिशायार्थे अतिशायने तमविष्ठनौ इत्यनेन सूत्रेण तमप् इति प्रत्ययः क्रियते।
कस्मात् शब्दात्? अन्तर इति शब्दात्। ततः पूर्वं किमुक्तम्? अन्तरशब्दः अत्र सदृशपर्यायः। सदृशः नाम समानः, तुल्यः, सदृशः, एते अर्थाः भवन्ति केषां? कस्य? अन्तर् इति शब्दस्य। अतः अन्तर्शब्दस्य सदृशः इति अर्थः यदि, तर्हि अन्तरतमः इत्यस्य कः अर्थः? अतिशयितः अन्तरः भवति अन्तरतमः इति अर्थः अन्तरतमः इत्यस्य। एवं वा न वा? अस्तु। तदाह नाम अतः कथयति। किं कथयति? प्रसङ्गे सति इत्यादिना सूत्रार्थं पश्यन्तु। सूत्रार्थः उच्यते प्रसङ्गे सति सदृशतमः आदेशः स्यात् इत्युच्यते। नाम स्थाने अन्तरतमः इति। प्रसङ्गे सति नाम यत्र प्रसङ्गः वर्तते, यत्र प्रसङ्गः वर्तते तत्र निश्चयेन कश्चन स्थानी वर्तते, कश्चन स्थानी भवति, कश्चन च आदेशः भवति इति अस्माभिः षष्ठीस्थानयोग इति सूत्रपठनवेलायां स्थानञ्च प्रसङ्गः इति यदुक्तं तत्र एषः विषयः अस्माभिः स्पष्टीकृतः। अवगम्यते किल? नाम यत्र स्थानविषयः नाम यत्र प्रसङ्गः कश्चन जायमानः वर्तते तर्हि तत्र कश्चन निवर्त्यः कश्चन च निवर्तकः भवत्येव। अतः एव तत्र प्रसङ्गार्थः सार्थकतां भजते, अन्यथा न। एवं खलु? तच्च अस्माभिः गतसूत्रे पठितमेव। नाम यः निवर्तते सः स्थानी भवति, यश्च निवर्तयति सः आदेशः भवति। अतः स्थानशब्दश्रवणेन एव तत्र कश्चन स्थानी कश्चन च आदेशः अपि उपस्थितः भवति। अर्थात् कश्चन निवर्त्यः कश्चन निवर्तकः अपि उपस्थितः भवत्येव। एवं खलु? स्थानशब्दस्य च उपस्थितिः कथं भवति? षष्ठीश्रवणेन भवति। अतः परस्परम् अत्र सम्बन्धः स्थापनीयः। स्थानशब्दः षष्ठीश्रवणेन उपस्थितः भवति। यथा इको यणचि नाम इकः स्थाने यण् इति। तर्हि स्थानशब्दः यदा उपस्थितः तदा निश्चयेन तत्र स्थानी कश्चन अस्ति। सः कः? इक्। आदेशः कः? यण्। अतः अत्र सूत्रे स्थाने अन्तरतमः इति सूत्रे स्थान इति शब्दश्रवणेन निवर्त्यनिवर्तकयोः उपस्थितिरपि जायते। नाम स्थानिनः अपि च आदेशस्यापि उपस्थितिः जायते एव। अतः तत्र सूत्रार्थे आदेशः इति अर्थः लभ्यते। समीचीनं। तत्र आदेशः इति अर्थः कुतः लब्धः इति यद्यपि वक्तव्यं केन व्याख्यात्रा, परन्तु तद्विषये सर्वमपि पूर्वम् उक्तमेव अस्ति। अतः आदेशः इति सूत्रार्थकरणसमये कुतः लब्धः इति अस्माभिः इदानीं स्वकीया बुद्धिः प्रयोक्तव्या। अत्र वस्तुतः यद् वक्तव्यं तत्सर्वम् उक्तं पूर्वमेव। कथं निवर्तकः लभ्यते, कथं निवर्त्यः भवति, प्रसङ्गशब्दस्य कः अर्थः भवति। अतः स्थानशब्दश्रवणेनैव वस्तुतः अत्र आदेशः इत्यपि अर्थः लभ्यते सूत्रार्थकरणसमये। वस्तुतः स्थानिनः अपि अत्र अर्थः लब्धः, परन्तु सः स्पष्टः विषयः इति कृत्वा सूत्रार्थे विशेषेण नोक्तं। सूत्रार्थे केवलम् एतावदेव उक्तं। किं? प्रसङ्गे सति सदृशतमः आदेशः स्यात्। नाम प्रसङ्गे सति, प्रसङ्गे नाम तदेव यत्र निवर्तकः एकः निवर्त्यश्च कश्चन भवति। निवर्त्यः एकः निवर्तकः नाम स्थानी कश्चन भवति, आदेशश्च कश्चन भवति। एवं खलु? यथा शराणां प्रसङ्गे दर्भैः प्रस्तरितव्यम् इत्यादौ यथा तथा। अतः अत्र आदेशः इत्यर्थः सूत्रार्थे लभ्यते। अतः सूत्रार्थः कथम् उक्तः पश्यन्तु। प्रसङ्गे सति नाम कस्यचित् स्थाने केनचित् भाव्यम् इति एतादृशः यदा अर्थः, नाम कस्यचित् स्थानिनः स्थाने केनचन आदेशेन यत्र भाव्यं तादृशप्रसङ्गे सति सदृशतमः एव आदेशः भवति। नाम तुल्यः नाम समान नाम सदृशतमः नाम अन्तरतमः यः वर्तते, अन्तरतमः नाम सदृशतमः अथवा समानतमः अथवा
तुल्यतमः यः वर्तते सः एव आदेशः भवति इति अर्थः भवति सूत्रस्य। समीचीनम्। अग्रे कथयति, एकस्य स्थानिनः अनेकादेशप्रसङ्गे सति, एवं खलु, नाम एकः कश्चन स्थानी भवति, तस्य स्थाने यदि अनेकः आदेशः प्राप्तः भवति, एवं खलु, तर्हि तादृश अनेकस्मिन् आदेशे प्राप्ते सति, तदेव कथयन्नस्ति खलु, एकस्य स्थानिनः अनेकादेशप्रसङ्गे सति यः स्थानार्थगुणप्रमाणतः स्थानिना सदृशतमः सः एव आदेशः भवति इत्यर्थः। पङ्क्तेः अर्थः अवगन्तव्यः। तत्र आन्तर्यं यद्भवति, आन्तर्यं नाम सादृश्यं, यच्च सादृश्यं तत्र सूत्रे उच्यमानं वर्तते। नाम प्रसङ्गे सति, नाम प्रसङ्गे सति नाम स्थाने सति, स्थाने सति नाम प्रसङ्गे सति सदृशतमः एव आदेशः भवतु। तर्हि तत्र तमपप्रत्ययस्य ग्रहणेन इदं ज्ञायते यत् इदम् आन्तर्यम्, आन्तर्यं नाम इदं सादृश्यम् अथवा अन्तरम् इदं यद्वर्तते, अन्तरमेव आन्तर्यं। तत्र अन्तरशब्दात् स्वार्थे श्ञञ् प्रत्ययः क्रियते। आन्तर्यं नाम सादृश्यं, सादृश्यं नाम सदृशता, सदृशस्य भावः इत्यर्थः, एवं खलु। अतः तत्र सादृश्यं नाम आन्तर्यं यद्वर्तते तत् चतुर्धा भवति इत्यर्थः। पङ्क्तिं पश्यन्तु, एकस्य स्थानिनः अनेकादेशप्रसङ्गे सति, नाम एकः स्थानी यद्वर्तते तस्य अनेकादेशः नाम अनेकविधः आदेशः यदा प्राप्तः भवति, तर्हि तादृश अनेकविधे आदेशे प्राप्ते सति यः स्थानार्थगुणप्रमाणतः स्थानिना सदृशतमः, एवं खलु। नाम तत्र स्थानतः यः सदृशतमः भवति, अथवा अर्थतः यः सदृशतमः भवति, अथवा गुणतः यः सदृशतमः भवति, अथवा स्थानतः यः सदृशतमः भवति, सः एव आदेशः भवति इति अर्थः। इति कस्य अर्थः नाम इति एवम् आहत्य सूत्रार्थः एवम् अस्माभिः ज्ञातव्यः भवति इत्यर्थः। नाम तत्र आन्तर्यं चतुर्विधं भवति। यत् अन्तरतमः नाम स्थाने अन्तरतमः आदेशः भवतु इति यद् उच्यमानं वर्तते खलु सूत्रेण, तत्र यद् आन्तर्यं नाम सादृश्यं यद् वर्तते तत् सादृश्यं चतुर्धः भवति इत्यर्थः। कथं तस्य सादृश्यस्य चत्वारः प्रकाराः? स्थानान्तर्यम्, अर्थान्तर्यं, गुणान्तर्यं, प्रमाणान्तर्यम्, अथवा स्थानकृतान्तर्यं, अर्थकृतान्तर्यं, गुणकृतान्तर्यं, प्रमाणकृतान्तर्यं च इति एवं चतुर्धः आन्तर्यं भवति। आन्तर्यं नाम सादृश्यम्, एवं किल। अतः तत्र कस्यचित् स्थानिनः स्थाने अथवा स्थानिनः प्रसङ्गे सति तस्य स्थानिवर्णस्य स्थाने स एव आदेशः भवति यः सदृशतमः भवति इत्युच्यते। तच्च सादृश्यं चतुर्धा भवति इत्युच्यते। सादृश्यं नाम आन्तर्यम् अथवा आन्तर्यं नाम सादृश्यं, तच्च आन्तर्यं चतुर्धा भवति इत्युच्यते। तस्य चत्वारः प्रकाराः अस्यां पङ्क्तौ उक्ताः एव। स्थानकृतान्तर्यम्, अर्थकृतान्तर्यं, गुणकृतान्तर्यं, प्रमाणकृतान्तर्यं च इति।
तर्हि तत्र अग्रे कथयति, नाम स्थानशब्देन किम् अवगन्तव्यम्, अर्थशब्देन किम् अवगन्तव्यं, गुणशब्देन किम् अवगन्तव्यं, प्रमाणशब्देन च किम् अवगन्तव्यम् इति वयं चतुर्विधानि आन्तर्याणि अधुना पठिष्यामः। तत्र चतुर्विधानाम् अपि आन्तर्याणाम् एकम् उदाहरणं वयं द्रक्ष्यामः। यतः अग्रे या परिभाषा अस्माभिः पठ्यते, यत्र अनेकविधमान्तर्यं तत्र स्थानत आन्तर्यं बलीयः इति या एषा परिभाषा अस्माभिः पठिष्यते, तस्याः परिभाषायाः स्पष्टतार्थं तत्र चतुर्विधं यद् आन्तर्यं भवति तत् चतुर्विधम् आन्तर्यं किं भवति, किं च तस्य चतुर्विध आन्तर्यस्य उदाहरणं भवति इति एषः विषयः अस्माभिः स्पष्टतया आदौ ज्ञातव्यः भविष्यति। ततः परमेव तत्र यत्रानेकविधमान्तर्यं तत्र स्थानतः आन्तर्यं बलीयः इत्यस्याः परिभाषायाः स्पष्टता भविष्यति। समीचीनं। तर्हि तत्र आन्तर्याणि चतुर्विधानि भवन्ति अथवा आन्तर्यं चतुर्विधं भवति इति तु तत्र भाष्यात् सिद्धान्तः स्वीक्रियते। भाष्ये एव तत्र चतुर्विधम् आन्तर्यं प्रपञ्चितं भवति इत्यस्मिन् विषये अपि व्याख्याता स्वयमेव अग्रे कथयिष्यति। एवं तर्हि तत्र अग्रे उच्यते, आदौ स्थानादीनाम् अर्थं कथयति। नाम चतुर्विधं यद् आन्तर्यम् उक्तं गतपङ्क्तौ किमुक्तं, नाम स्थानार्थगुणप्रमाणतः स्थानिना सदृशतमः एव आदेशः भवति। नाम चतुर्विधं यद् आन्तर्यं गतपङ्क्तौ उक्तं स्थानार्थगुणप्रमाणकृतम् आन्तर्यं चतुर्विध आन्तर्यं यद्भवति तत्र एकैकस्य अर्थं कथयति। अत्र स्थानशब्देन ताल्वादिस्थानं विवक्षितं ज्ञायते। नाम स्थाने सति सदृशतमः आदेशः स्यात् इति उक्तं खलु। सूत्रे विद्यमानस्य स्थाने इत्यस्य अर्थः भिन्नः। अत्र किञ्चित् भवन्तः अवधानं कुर्वन्तु। स्थानेन्तरतमः इत्यत्र उक्तस्य स्थानशब्दस्य भिन्नः अर्थः। समीचीनं। नाम स्थाने सति, स्थाने नाम प्रसङ्गे सति, यच्च अस्माभिः स्थाने षष्ठीस्थाने योग इत्यत्र स्थाने इति यः शब्दः पठितः सः अर्थः भिन्नः। तत्र स्थानशब्दस्य अर्थः भिन्नः। स च गतसूत्रे यः अस्माभिः स्पष्टीकृतः सः अर्थः स्थानशब्देन ग्राह्यः। परन्तु सूत्रे अन्तरतमः नाम आन्तर्यं यदुच्यते, नाम प्रसङ्गे सति सदृशतमः एव आदेशः भवति इति यदुच्यते, तत्र आन्तर्यं नाम आन्तर्यं यच्चर्चितं सूत्रे, आन्तर्यं नाम सदृशता अथवा अन्तरता अथवा समानता इति तत्र यच्चतुर्विधम् आन्तर्यं यदुक्तं तच्चतुर्विधम् आन्तर्यं तस्मिन् चतुर्विधे आन्तर्ये प्रथमं यद् आन्तर्यं नाम सादृश्यं, प्रथमं यत् सादृश्यम् उच्यते स्थानकृतसादृश्यं, तत्र विद्यमानस्य स्थानशब्दस्य भिन्नः अर्थः। अतः तत्र किञ्चित् जागरूकतया स्पष्टतां कुर्वन्तु। पश्यन्तु व्याख्याता किं कथयन् अस्ति। नाम चतुर्विधम् आन्तर्यं नाम चतुर्विधं सादृश्यं यद् उच्यमानं वर्तते तत्र चतुर्विधे अपि आन्तर्ये स्थानशब्दः स्थानकृत आन्तर्यं यद् उच्यते तत्र स्थानशब्देन ताल्वादिस्थानं विवक्षितम्। चतुर्विध आन्तर्ये प्रथमम् आन्तर्यं यद् वर्तते स्थानकृत आन्तर्यं तत्र तेन स्थानशब्देन अस्माभिः प्रसङ्गार्थः नावगन्तव्यः। प्रसङ्गार्थस्तु सूत्रे प्रयुज्यमानस्य स्थानशब्दस्य एव अवगन्तव्यः, येन च प्रसङ्गार्थः अवगम्यते। प्रसङ्गश्च
तदेव कश्चन एकः निवर्त्यः भवति, अपरश्च निवर्तकः भवति इति अर्थः तत्र बुध्यते। अतः सूत्रे विद्यमानस्य स्थानशब्दस्य अर्थः भिन्नः। नाम कस्यचित् प्रसङ्गे सति कस्यचित् निवृत्तिः कर्तव्या भवति, कस्यचित् च प्रवृत्तिः कर्तव्यः भवति इति एतादृशः अर्थः सूत्रे विद्यमानस्य स्थानशब्दस्य। परन्तु सूत्रे यद् आन्तर्यं चर्च्यमानं वर्तते अन्तरतमः इत्यनेन शब्देन, तस्य आन्तर्यस्य ये चत्वारः अर्थाः भाष्ये उक्ताः स्थानार्थगुणप्रमाणादयः, तत्र प्रथमस्य स्थानशब्दस्य अर्थः नाम ताल्वादीनि उच्चारणस्थानानि तत्र स्थानशब्देन ग्राह्यानि। अतः ताल्वादिस्थानकृत आन्तर्यम् इति स्थानकृतान्तर्येण अस्माभिः अवगन्तव्यम्। अतः तदेव अत्र उक्तम्। अत्र स्थानशब्देन ताल्वादिस्थानं विवक्षितं, न तु प्रसङ्गार्थः। समीचीनं। द्वितीयम् आन्तर्यं गतपङ्क्तौ किं लक्षितम्? अर्थान्तर्यम्, अर्थात् अर्थकृत आन्तर्यम्। आन्तर्यं नाम सादृश्यम्। अतः अर्थः नाम कस्यचित् शब्दस्य कश्चन अर्थविशेषः। यथा अग्नि इत्यस्य कः अर्थः भवति? अग्निशिखारूपः, अग्निशब्दवाचकः कश्चन पदार्थविशेषः। स एव अर्थः अत्र अर्थशब्दस्य ग्राह्यः। अर्थः नाम अभिप्रायः, अथवा तत्र कस्यचित् अस्मात् शब्दात् अयमर्थः बुध्यते इत्यादौ अग्न्यादीनाम् अग्निशिखादिरूपः यः अर्थः गृह्यते सः अर्थः अत्र अर्थशब्देन ग्राह्यः। स च विषयः स्पष्टः एव इति कृत्वा अर्थशब्देन अत्र किं ग्राह्यम् इति व्याख्याता न कथयन्नस्ति। नाम द्वितीयस्य आन्तर्यस्य अर्थं, द्वितीयम् आन्तर्यं किम्? अर्थान्तर्यम्, अर्थकृत आन्तर्यम् अथवा अर्थाख्यम् आन्तर्यम्। तस्य आन्तर्यस्य विषये व्याख्याता न कथयन्नस्ति, तत् त्यक्तवान् अस्ति। वस्तुतः वक्तव्यम्, अर्थशब्देन अत्र किं ग्राह्यं तद् वक्तव्यं, परन्तु सः विषयः स्वतः एव स्पष्टः इति कृत्वा न उक्तवान् स्यात् इति अहं भावयामि। व्याख्याता साक्षात् चतुर्विधे आन्तर्ये स्थानार्थगुणप्रमाण इत्यादि चतुर्विधे आन्तर्ये प्रथमस्य स्थानकृत आन्तर्य नाम स्थानान्तर्यस्य अर्थम् उक्त्वा, नाम ताल्वादिस्थानमत्र स्थानशब्देन अवगन्तव्यम् इति उक्त्वा, ततः साक्षात् तृतीयं यद् आन्तर्यम् उक्तं पूर्वम् अथवा भाष्ये अथवा गतपङ्क्तौ यत् तृतीयम् आन्तर्यम् उक्तं गुणान्तर्यं नाम गुणकृत आन्तर्यम् इति यदुक्तं, गुणकृतसादृश्यं यदुक्तम् अथवा गुणाख्यम् आन्तर्यं यदुक्तं, तस्य विषये एव अग्रे स्पष्टतां कुर्वन्नस्ति। कथयति गुणशब्देन प्रयत्नः विवक्षितः इति तत्र अनुषङ्गेण ज्ञातव्यम्। नाम गुणशब्देन अत्र प्रयत्नः विवक्षितः इति। चतुर्विधे आन्तर्ये गुण इत्यस्मात् भवन्तः अदेङ्गुणः इत्यत्र यः गुणः उक्तः तं गुणं मा अवगच्छन्तु, परन्तु गुणः नाम अत्र प्रयत्नः। समीचीनं। प्रयत्नश्च कः भवति इति अस्माभिः पूर्वं दृष्टमेव। तत्रापि विशेषण अत्र बाह्यप्रयत्नाः गृहीष्यन्ते। गुणशब्देन अत्र के गृह्यन्ते? बाह्यप्रयत्नाः गृह्यन्ते। अस्तु, गुणकृत आन्तर्यस्य यदा उदाहरणं वयं द्रक्ष्यामः तदा एव विषयः विस्तरेण स्फुटः भविष्यति। अस्तु, चतुर्थम् आन्तर्यं किम् उक्तं? प्रथमम् आन्तर्यं किम् उक्तं? स्थानकृत आन्तर्यं। द्वितीयम् आन्तर्यं किम् उक्तं? अर्थान्तर्यम्, अर्थात् अर्थकृत आन्तर्यं।
तृतीयम् आन्तर्यं किम् उक्तं? गुणकृत आन्तर्यं। स्थानार्थगुणप्रमाणादयः उक्ताः खलु अत्र आन्तर्यत्वेन। चतुर्थं तत्र आन्तर्यम् उक्तं प्रमाणान्तर्यं। तर्हि अत्र प्रमाणशब्देन भवद्भिः किं ग्राह्यं? तस्य विषयस्य अग्रे स्पष्टीकरणं कुर्वन्नस्ति, कथयति। प्रमाणशब्देन एकदद्विमात्रादिपरिमाणं विवक्षितम् इति योजनीयम् अनुषङ्गेण, यच्च प्रथमायां पङ्क्तौ योजितं। प्रथमा पङ्क्तिः नाम अत्र स्थानशब्देन ताल्वादिस्थानं विवक्षितम् इति। एवं गुणशब्देन प्रयत्नः विवक्षितः इति वक्तुम् इष्टः, विवक्षितः। एवमेव प्रमाणशब्देन एकदद्विमात्रादिपरिमाणं विवक्षितम् इति। प्रमाणं नाम मात्रा, नाम एका मात्रा, तस्याः यत् परिमाणं भवति तदत्र प्रमाणशब्देन गृह्यते। द्विशब्देन द्विमात्रात्मकं यावत् परिमाणं भवति तावत् परिमाणं वा अत्र प्रमाणशब्देन विवक्षितम्। अथवा त्रिमात्रात्मकं वा यत् परिमाणं भवति, अथवा अर्धमात्रात्मकं वा परिमाणं भवति, तत्सर्वमपि मात्रागतं परिमाणं यद् वर्तते तद् मात्रागतं परिमाणम् अत्र चतुर्थेन आन्तर्येण, नाम तच्च चतुर्थम् आन्तर्यं प्रमाणाख्यं भवति, तेन प्रमाणाख्येन चतुर्थेन आन्तर्येण तद् अस्माभिः अवगन्तव्यम् इत्यर्थः। अतः अस्माभिः यद्यपि सूत्रम् अवगन्तव्यं वर्तते किं स्थानेन्तरतमः, परन्तु स्थानेन्तरतमः इत्यस्य यः सूत्रार्थः कृतः, कः प्रसङ्गे सति सदृशतमः आदेशः स्यात् इति, तस्य अवगमनाय एतत् चतुर्विधम् आन्तर्यम् अवश्यम् अस्माभिः अवगन्तव्यं भवति। अन्यथा स्थानेन्तरतमः इत्यस्य सूत्रस्य अर्थस्य बोधः एव न भवति, अर्थः एव न अवगम्यते। अतः तत्र चतुर्विधानि आन्तर्याणि कानि इति स्पष्टता भवेत्। आदौ तु चत्वारि आन्तर्याणि कानि इति चेत् स्थानान्तर्यम्, अर्थान्तर्यं, गुणान्तर्यं, प्रमाणान्तर्यम्, इमानि चत्वारि आन्तर्याणि अस्माभिः बुद्धौ स्थापनीयानि। येषां चतुर्विधानाम् आन्तर्याणां प्रसङ्गः कुतः अत्र उपस्थितः इति चेत् सूत्रे उक्तम्, अतः उपस्थितः। सूत्रे किम् उक्तम्? अन्तरतमः इत्युक्तम्। अन्तरतमः नाम सदृशतमः। तत्र च यद् आन्तर्यम् उच्यमानं वर्तते, नाम यः अन्तरपदार्थः, नाम यः सदृशपदार्थः उच्यमानः वर्तते, सः चतुर्विधः भवति इत्यर्थः। अतः कः सः चतुर्विधः इति तु अस्माभिः अधुना अत्र स्पष्टीकृतमेव। समीचीनम्। अतः इदानीम् इतः परं वयम् एकैकमपि आन्तर्यमादाय तस्य उदाहरणानि द्रक्ष्यामः। अतीव आवश्यकमस्ति। एतेषाम् आन्तर्याणां नाम प्रत्येकं यद् आन्तर्यं वर्तते तस्य उदाहरणस्य सूक्ष्मतया चर्चा अत्रैव अस्माभिः कर्तव्या। ततः परं यतः एतेषां चतुर्णाम् आन्तर्याणाम् उदाहरणपूर्वकम् अस्माभिः अत्रैव यदा स्पष्टता करिष्यते, ततः परम् एव अत्र या अग्रिमा परिभाषा उक्ता वर्तते, यत्र अनेकविधमान्तर्यं तत्र स्थानत आन्तर्यं बलीयः, तस्याः परिभाषायाः अवगमनं ततः परम् एव अस्माभिः कर्तुं शक्ष्यते, अन्यथा कष्टम्। अतः महता यत्नेन महता च श्रमेण अमीषां चतुर्णाम् अपि आन्तर्याणां वयम् उदाहरणमुखेन चर्चाम् अग्रिमे पाठे करिष्यामः। नाम एते अत्रैव अवगन्तव्याः महता श्रमेण इत्यर्थः। चर्चा तु अग्रिमे पाठे भविष्यति इत्यर्थः। समीचीनं। तत्र स्थानतः यथा दध्यत्र इत्यत्र एकैकस्य आन्तर्यस्य वयं
स्पष्टताम् अग्रे करिष्यामः। अद्य तावत् एतावानेव विषयः अत्र पठित्वा उपसंह्रियते। अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। एवञ्च ग्रन्थस्यास्य प्रकरणस्यास्य 8मः पाठः समाप्तः भवति परिभाषाप्रकरणस्य।